चरण शरण जिय सर्व दुख हारि दिन सेवक वैकुंठ करई भारी। संताकारं शिखरिशयनं नीलकण्ठ सुरेशं विश्वदारं स्फटिकसदृशं शुभवर्णं शुभाङ्गं गौरीकान्तं तृतयनयनं जगविधानं गम्यं वन्दे विष्णुं भवहरं सर्वलोकैकनाथं। वेदवादिदेववीरेश्वराय योगादिदेवक्रं ओम नमः शिवाय। सदापराधि सर्वदुःखशमनं करं नमः। प्रभुदयामय क्रमदायको ओम नमः शिवाय। मृत्युंजय अपराध खंडनं करं महाप्रभु। यजमानं मंगलकरं अनुष्ठानं मंगलकरं इष्टखंडनं करं दुःख व्याधि निवारणं करं। यजमान मंगलकर्यार्थे इष्टखंडनार्थे दुःख व्याधि निवारार्थे महाप्रभु श्रीमस्तके कजलदानमिनि योगं ओम नमः शिवाय। त्रैलोक्यनाथाय हे त्रिनयन नारायण प्रिय दयामय शक्तिनाथं हे विशेश्वर विशेभव अक्रम कर्मदायक ओम नमः शिवाय। जगज्जनाय प्रभु अक्रम कर्मदायक त्रैलोक्यनाथाय जगन्म मंगल इष्ट खंडनार्थे कामना पूर्ण कर्यार्थे महाप्रभु श्रीमस्तके मानसिक वस्त्रदानमिनि योगं हृदयामय दया सागरं सकल इष्ट सकल व्याधि मोचनं करन्तु महिमामणि महिमा प्रकाश करन्तु मृत्युंजय अपराध खंडनं करन्तु महाप्रभु। सकल इष्ट खंडनं सकल दुःख व्याधि मोचनं करन्तु महिमामणि महिमा प्रकाश करन्तु हे मृत्युंजय अपराध खंडनं करन्तु हृदयादिदेव शंकर भगवान देवाय। मङ्गलकालिङ्गी सदा अनुष्ठान मंगल कर्यार्थे इष्टखंडनार्थे ददान मंगल कर्यार्थे महाप्रभु श्रीमस्तके मानसिक लिम्बुरसदानमिनि नमः शिवाय त्रैलोक्यनाथाय।